बिर्व्याशे माहि देवाहितान जदायुः द्यौःशान्तिरान्तरिक्षग्ः शान्तिः पृथिवी शान्तिरापः शान्तिरोकादयः शान्तिः वनस्पतय शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहासे ततो नो अभयं कुरु शान्नः कुरु प्रजाभ्यो भयान्नः पशुभ्यः विश्वानि देवसवितुर्दुरिता निपरासुव जदपदरान्तन्न आसुव ॐ स्वस्ति। धन्यवादः। गुजरात राज्य क्रीड़ा युव सांस्कृतिक प्रवृत्ति विभाग अंतर्गत संस्कृत साहित्य अकादमी गांधीनगर द्वारा संस्कृत भारत्याः सहयोगेन समायोजितो वर्तते वेद शास्त्र पारंगत संस्कृत पंडित सम्मानस्य साहित्य गौरव पुरस्कारस्य युव गौरव पुरस्कारस्य संस्कृत कुटुंब सम्मानस्य च समर्पण समारंभः। महाकवि कालिदास जन्मजयंतीं निमित्तीकृत्य आषाढस्य प्रथम दिवसे संस्कृतोत्सव इति नामना अयं कार्यक्रमः प्रतिवर्षं सम्यक् आचर्यते इति तु सुविदितम्। अद्यापि तस्मिन्नेव कार्यक्रमे वयं सम्मिलिताः स्मः। कार्यक्रमे अस्मिन् ललित पटेलः तत्र भवतां संस्कृतानुरागिणां हार्दम् अभिवादनं करोमि। इदानीं 2014 तथा 15 ये पुरस्कारं प्राप्तवन्तः तेषां पण्डितानां नामानि अहं क्रमेण अत्र वच्मि, ते कृपया अत्र मञ्चस्थाः भवन्तु इति निवेद्यन्ते। शुक्लमहोदयः, ते कृपया भवन्तः अत्र आगत्य मञ्चस्थाः भवन्तु। तेषां परिचयम् अपि अहं वच्मि। शुक्लयजुर्वेदपण्डित श्री प्रमोदराय प्राणशंकर शुक्लजी महोदयस्य जन्म मोर्बी जनपदे 14/11/1933 दिनाङ्के अभवत्। शुक्लयजुर्वेदे इमे महोदयाः संहितापाठिनः वर्तन्ते। प्रमोदराय शुक्लमहाभागाः मोर्बी नगरे श्री धरणीधर शर्म गुरुजी समीते संहितायाः अध्ययनम् अकुर्वन्। ते पञ्च छात्रान् वेदपाठं पाठितवन्तः, एवञ्च रवाजी राज संस्कृतपाठशाला मोर्बी इत्यत्र आचार्यरूपेण अपि सेवाकार्यम् अकुर्वन्। मोर्बी राज्ये वर्षाणि यावत् शास्त्रीरूपेण कार्यमपि विहितं महोदयैः। श्री शुक्लमहोदयः गुजरात राज्य संस्कृत परिषदः साहित्यशास्त्रिणः वर्तन्ते इदानीम्। एतेषां परम्परागत पण्डितानां सम्माननेन वयम् आनन्दम् अनुभवामः, हर्षं च अनुभवामः। इदानीं सामवेदपण्डिताः सन्ति श्री नारायणभाई रामप्रसाद त्रिपाठीजी महोदयः, कृपया भवन्तः अपि मञ्चस्थाः भवन्तु, वयं करध्वनिना तेषाम् अभिवादनं कुर्मः। अहमदाबाद जनपदस्य सरखेज ग्रामे 9/1/1959 दिनाङ्के तेषां जन्म अभवत्। बीकॉम पर्यन्तम् अधीत्य श्री त्रिपाठी महोदयः परम्परागत संस्कृतस्य सामवेदस्य च अध्ययनं कृतवन्तः। तेषां गुरवः आसन् सामवेदपण्डिताः स्वर्गस्थ श्री विष्णुप्रसाद त्रिभुवनदास त्रिपादीवर्याः, ते अपि गुजरात राज्यसम्मानिताः सामवेदपण्डिताः आसन्। संस्कृतभाषासाहित्येन सह विशेषरूपेण इमे महानुभावाः सामवेदमन्त्रसंहितायां पारङ्गताः सन्ति। 77 वर्षथि
सर्खेजस्त श्री दत्त मंदिरे सेवारताः वर्तन्ते इमे महोदयाः। विशेष रूपेण ते परंपरा अनुसारं छात्रान सामवेद रुद्र संहितायाः अभ्यासं पाठनं कारयन्ति। तेषां अनेन वेद शास्त्र पारंगत संस्कृत पंडित सम्माननेन वयं नितरां हर्षम अनुभवामः, आनंदं च अनुभवामः। इदानीं शास्त्र पंडिताः ये सन्ति ते श्री विश्वनाथ गोकलदास शास्त्रीजी महोदयाः। वयं करध्वनिना तेषामपि अभिवादनं कुर्मः। तेषां जन्म मुंबई नगरे 8/3/1942 तमे वर्षे अभवत्। श्री शास्त्रीजी गुजरात विश्वविद्यालये अधीत्य एमए पीएचडी च पदवीं प्राप्तवन्तः। श्री भोजदेव कृत सरस्वती कंठाभरणम् एवं वैदिक व्याकरणम् च इत्यनयोः तुलनात्मकम् अभ्यासं कृत्वा ते महाशोध निबंधम् लिखितवन्तः। वाराणसीस्थ संस्कृत विश्वविद्यालयात् ते 1962 तमे वर्षे शास्त्री पदवीं, 1967 तमे वर्षे व्याकरणाचार्य पदवीं च प्राप्तवन्तः। राधनपुरस्थ श्री टी ए सत्वानी आर्ट्स एंड जेवी गोकल कॉमर्स कॉलेज मध्ये 1973-2004 पर्यन्तम् आचार्य रूपेण सेवां कृतवन्तः। सेवानिवृत्त्यानन्तरं वर्षद्वयं यावत् डॉक्टर बाबा साहेब आंबेडकर मुक्त विश्वविद्यालयस्य अहमदाबादे निदेशकत्वेन कार्यम् अकुर्वन्। संस्कृत निबंध मंजूषा, संज्ञा प्रकरणम्, कारक प्रकरणम्, संस्कृत वाक्य रचना कौमुदी, संस्कृत भाषा कौशलम् इत्यादि ग्रंथानां रचना अपि तैः कृता। एतेषां वेदशास्त्र पारंगत संस्कृत पंडित सम्माननेन वयं हर्षं गौरवं च अनुभवामः, अभिवादनं च कुर्मः। इदानीं 2015-16 वर्षस्य ये वेदशास्त्र पारंगत संस्कृत पंडित सम्माननं लभमानः त्रयः पंडिताः सन्ति, तेषां अहं क्रमेण परिचयं वच्मि। तत्र आदौ अथर्ववेद पंडितः श्री नवीन चंद्र अंबालाल पंचोली महोदयः। वयं उत्साहेन करध्वनिना तेषां अभिवादनं कुर्मः। एतेषां जन्म पाटन जनपदस्थ मातपुर नामके ग्रामे अभवत्। श्री नवीन भाई पंचोली जी पेटलाद नगरे संस्कृतम् अधीतवन्तः। किंच वाराणसीस्थ संपूर्णानंद संस्कृत विश्वविद्यालयात् एवं बृहद गुजरात संस्कृत परिषदः, वेरावलस्थ श्री सोमनाथ संस्कृत विश्वविद्यालयात् भिन्न भिन्न शास्त्री पदवीं आचार्य पदवीं च प्राप्तवन्तः इमे महानुभावः। अथर्ववेदस्य ते ज्ञाता सन्ति। श्री वासुदेव भाई रमणिकलाल पंचोली गुरु सकाशात् ते परंपरागत अथर्ववेदस्य अध्ययनम् अकुर्वन्। अथर्ववेद संहिता पाठिनः श्री पंचोली जी सात्रद्वयम् अथर्ववेदं पाठितवन्तः। 1986 अद्यावधि श्री पंचोली जी पेटलादस्थ श्री नारायण संस्कृत महाविद्यालये आचार्य रूपेण सेवारताः सन्तः। संस्कृत भाषायाः प्रचारं प्रसारम् अपि कुर्वन्ति। तेषां वेदशास्त्र पारंगत संस्कृत पंडित सम्माननेन वयं हर्षान्विताः गौरवान्विताः च स्मः, तेषां अपि अभिवादनं कुर्मः। एवं 15-16 वर्षस्य शास्त्र पंडिताः सन्ति सुविख्याताः डॉक्टर वसंत कुमार मनुभाई भट्ट महोदयाः। तेषां अपि वयम् अभिवादनं कुर्मः। भवन्तः मंचस्थाः भवन्तु इति निवेदनम्। तेषां जन्म 21/2/1953 तमे वर्षे अभवत्। पाणिनी व्याकरण पद्धतौ ते पीएचडी पदवीं लभमानाः डॉक्टर वसंत कुमार भट्ट महोदयाः भाषा विज्ञाने अपि अनुस्नातक डिप्लोमा अभ्यासक्रमम् अपि पठितवन्तः। वाराणस्यां सुप्रसिद्ध वैयाकरण केसरी पंडित श्री बालकृष्ण पंचोली गुरुणां चरणकमलेषु उपविश्य परंपरागत शास्त्राभ्यासम् अकुर्वन् श्री भट्टवर्यः। तत्रापि विशेष रूपेण पाणिनीय संस्कृतस्य परंपरागत व्याकरणाभ्यासं कृतवन्तः इमे महानुभावः। गुजरात विश्वविद्यालये संस्कृत भाषा साहित्य भवने आचार्यत्वेन कार्यं संपादितवन्तः श्री भट्ट महोदयः। सेवानिवृत्त्यनन्तरं हेमचंद्राचार्य उत्तर गुजरात विश्वविद्यालये अपि अंशकालीन प्राध्यापकत्वेन सेवारताः सन्ति। आधुनिक संगणकयन्त्रेण इत्युक्ते कंप्यूटर तेन सह प्राचीन संस्कृत भाषा संयोजन क्षेत्रे समीक्षित
पाठ संपादन क्षेत्रे च महोदयानां गभीरं अध्ययनं संशोधनं च वर्तते। राष्ट्रीय हस्तप्रत मिशन संस्थायाः अपि विषय निष्णात रूपेण सेवां प्रदत्तवन्तः इमे महोदयाः। तेषां 30 अधिकाः ग्रन्थाः प्रकाशिताः सन्ति। विविधाः संशोधनलेखाः अपि नैकेभ्यः संस्थाभ्यः प्रकाशिताः वर्तन्ते। एतादृशानां महानुभावानां वेदशास्त्रपारङ्गत संस्कृतपण्डित सम्माननेन ममुद्यते अस्माकं स्वान्तं। तेषां भूयो भूयः अभिवादनं कुर्मः। 15 16 शास्त्रपण्डिताः सन्ति। डाक्टर् रामकिशोर त्रिपाठी महोदयाः, तेषामपि अभिवादनं कुर्मः। भवन्तः अपि मञ्चस्थाः भवन्तु। तेषां जन्म द्वितीयदिनाङ्के 8 मासस्य 1951 वर्षे अभवत्। श्री सम्पूर्णानन्द संस्कृतविश्वविद्यालये वाराणसीतः शास्त्रीपदवीं प्राप्तवन्तः श्री त्रिपाठी महोदयाः। तदनु कर्णावतीस्थ श्री बृहद् गुजरात संस्कृत परिषदः संस्कृतव्याकरणशास्त्रे शिक्षाशास्त्रीं कृतवन्तः। श्री त्रिपाठीजी श्री समर्थ संस्कृत महाविद्यालय अहमदाबादे 1972 1985 पर्यन्तं प्रधानाचार्यरूपेण सेवां कृतवन्तः। तत्र व्याकरणसाहित्ययोः अध्यापनं कृतवन्तः। एवञ्च MJP संस्कृत महाविद्यालये तथा श्री वर्तन्तु संस्कृत महाविद्यालये प्रधानाचार्यरूपेण सेवां कृत्वा शास्त्रीकक्षायाम् आचार्यकक्षायां च अध्यापनम् अकुर्वन्। इमे महोदयाः नाटकद्वयस्य लेखनं मञ्चनं च कृतवन्तः। वैष्णवी शक्तिपीठ इति हिन्दीग्रन्थः तथा भक्तिसरिता इति संस्कृतगीतग्रन्थः च सम्पादितौ महोदयैः। तत्र भवतां वेदशास्त्रपारङ्गत संस्कृतपण्डित सम्माननेन मोमुदिताः वयं गौरवम् अनुभवामः, अभिवादनं च कुर्मः। इदानीम् अस्य वर्षस्य 16 वर्षस्य संस्कृतसाहित्यगौरवपुरस्कृताः सन्ति डाक्टर् शान्तिकुमार मपण्ड्या महोदयाः। पुनः करध्वनिना तेषाम् अभिवादनं कुर्मः। भवन्तः मञ्चस्थाः भवन्तु इति निवेद्यन्ते अस्माभिः। डाक्टर् पण्ड्या महोदयस्य परिचयमहं यच्छामि। तेषां जन्म मेहसाणा जनपदस्य नसादा नामके ग्रामे 1941 वर्षे अभवत्। तस्मिन् दिवसे शिक्षकदिवसः आसीत्। तेषां जन्मदिवसः एव शिक्षकदिवसः आसीत्। प्राथमिकं शिक्षणं नदासाग्रामे, माध्यमिकं शिक्षणं जोटानाग्रामे वडनगरे च, तथा उच्चशिक्षणं अहमदाबादस्थ HK आर्ट्स् कालेज् मध्ये प्राप्तवन्तः इमे महानुभावाः। भोजे विद्याभवनतः PhD कृतवन्तः डाक्टर् पण्ड्याजी। अहमदाबादस्य सेण्ट् जेवियर्स् महाविद्यालयस्य अध्यक्षचराः डाक्टर् शान्तिकुमार पण्ड्या महोदयाः विद्वांसः अध्यापकाः वाग्मीनः च सन्ति इति शिक्षणजगति प्रसिद्धम्। महाभारतम् इति तेषाम् अध्ययनस्य प्रवचनस्य च प्रियो विषयः। समग्रस्य गुजरातस्य महाविद्यालयेषु विश्वविद्यालयेषु च विविधेषु परिसंवादेषु तालीम् केन्द्रेषु चर्चासभासु च तेषां प्रवचनानि लोकप्रियानि जातानि। तेषां सम्पादितानि पाठ्यपुस्तकानि तथा सम्पादिताः विवेचनग्रन्थाः विविधेषु महाविद्यालयेषु विश्वविद्यालयेषु व्यापकरूपेण स्वीकृताः सन्ति। तेषां PhD मार्गदर्शने निदर्शने च त्रयः अन्तेवासिनः PhD पदवीं प्राप्तवन्तः। गाम्ना तीरथ एवं सुखनो सूरज इति गुजरातीभाषायाः कृतिद्वयेन राष्ट्रियपदकम् अपि प्राप्तम्। संस्कृतसाहित्य अकादमी द्वारा 1994 वर्षे गुजरातमा महाभारतने आधारे रचायेला महाकाव्यो अने रूपको इति पुरस्कृतः तेषां। गुजरात राज्य पाठ्यपुस्तक मंडल द्वारा ते नवम कक्षातः द्वादश कक्षा पर्यन्तं विविधानि पुस्तकानि तैः संपादितानि। तत्र संपादकत्वेन परामर्शकत्वेन सेवाकार्यम् अकुर्वन् श्री पण्ड्याजी महोदयः। डाक्टर् शान्तिकुमार पण्ड्या महोदयः 2016 वर्षस्य साहित्यगौरवपुरस्कारेण पुरस्कृताः भवन्ति। अनेन वयं मोमुदिताः गौरवान्विताः च भवामः। तेषाम् अभिनन्दनं कुर्मः। इदानीं 2016 वर्षस्य युवगौरवपुरस्कारं लभमानाः डाक्टर् योगेश त्रिवेदी महोदयाः सन्ति। तान् अपि सम्प्रार्थये। कृपया भवन्तः अपि मञ्चस्थाः भवन्तु। तेषां जन्म 1981 वर्षे वडोदरानगरे अभवत्।
संप्रति एमएस यूनिवर्सिटी वडोदरा संस्कृत महाविद्यालये सहायकाचार्य रूपेण सेवारताः प्रवर्तन्ते इमे महानुभावाः। सौराष्ट्र विश्वविद्यालयात् बीएड पदवीं प्राप्तवन्तः तथा च एमएस विश्वविद्यालयात् पीएचडी पदवीं प्राप्तवन्तः। डॉक्टर त्रिवेदी महोदयानां सप्त पुस्तकानि प्रकाशितानि सन्ति, द्वादश संशोधनपत्राणि विलिख्य विविधेषु राष्ट्रीय अंतरराष्ट्रीय परिसंवादेषु भागं ऊढवन्तः इमे महानुभावाः। रिसर्च अने कंसल्टेंसी सेल एमएस विश्वविद्यालय पक्षतः प्रोजेक्ट कार्यमपि संपादितवन्तः ते। संस्कृत भारत्याः वडोदरा जनपदस्य विभाग संयोजक रूपेण उत्तरदायित्वम् इदानीं प्रवहन्तः सन्ति। अस्मिन् वर्षे ते संस्कृत साहित्य अकादमी गांधीनगर द्वारा युव गौरव पुरस्कारं लभन्ते, तदर्थं भूयो भूयः तेभ्यः शुभकामनाः, अभिनन्दनं कुर्मः तेषामपि। एवञ्च कुटुम्बद्वयं संस्कृत कुटुम्ब पुरस्कारं इदानीं प्राप्नोति, तेषां नामानि अहं वच्मि। तत्र आदौ सुश्री स्मिता भरत जोशी, उत्थाय कृपया, हाँ उत्थिता अस्ति भवती, इदानीं अग्रे उपविशतु। तस्याः पतिः भरत भाई अपि संस्कृतेन व्यवहारं करोति, पुत्री द्वयम् अपि संस्कृतेन संभाषणं करोति, एवम् एकः पुत्रः, पञ्च जनाः अपि गृहे संस्कृतेन व्यवहारं कुर्वन्ति, संस्कृतेन संभाषणं कुर्वन्ति। आखु घर एमनु पाँच सभ्यो जे छे ए पाँचे पाँच संस्कृत में व्यवहार करे छे, एटला माटे एमनु घर संस्कृत गृहम इति उद्घोष्यते। इदानीं संस्कृत कुटुंब सम्मानेन वयं हर्षम अनुभवामः, आनंदम च अनुभवामः। एव श्री नितिन आचार्यः अत्र उपस्थितः, तस्य कुटुंबम अपि संस्कृत गृहं वर्तते। तस्य पत्नी प्राची भगिनी, प्राची आचार्य अत्र उपस्थिता, एवं एका पुत्री जयंती, हाँ एते त्रयः अपि संस्कृतेन संभाषणं कुर्वन्ति, व्यवहारं कुर्वन्ति, तेषां गृहम् अपि संस्कृत गृहम् अस्ति। तो संस्कृत गृहनी परिभाषा एवी छे के जे घर में बधा ज सभ्यों संस्कृत में संभाषण करी सकता होय, संस्कृत में व्यवहार करता होय, मोटा भागे एमनो आदान प्रदान, विचारों आदान प्रदान संस्कृत में थतु होय, एवा बन्ने कुटुंबों आजे आ साहित्य अकादमी द्वारा संस्कृत कुटुंब सम्मान करता अपने आनंद अनुभवीए छे। एतेषां सर्वेषां महानुभावानां वयम् अत्र अभिवादनं कुर्मः। इदानीं अचिरादेव राज्यपाल महोदया अत्र समागमिष्यन्ति, तदा अस्माकं कार्यक्रमस्य प्रारम्भो भविष्यति। तावत् वयं गीतं गास्यामः, किन्तु आदौ एका सूचना वर्तते। एतादृशम् एकं पत्रं सर्वेभ्यः दत्तम् अस्ति, कृपया एतद् गुजरातीभाषया भवन्तः प्रपूर्य अत्र यच्छन्तु गमनसमये। आ फोर्म भरिने तमे गुजराती भाषा में अँ थी जता पेला एक भाई अँ उभा रहेशे, तेमने आपीने जोजो एवी विनंती छे। तो दरेक ने नम्र विनंती के आ फॉर्म गुजराती में भरी अने पाछु आपू। हाँ तावत पर्यंतम तदेव गीतम पुनः गायामः, वयम सर्वे मिलित्वा अहम गायामि भवन्तः अनुगायन्तु। पाठयेम संस्कृतम जगति सर्वमानवान्, प्रापयेम भारतम सपदि परम वैभवम, व्यक्ति योजकत्वमेव। कृपया सर्वे गायामः, उत्साहेन गायामः। व्यक्ति योजकत्वमेव नायकत्वलक्षणम्, धर्मसेवकत्वमेव शास्त्रतत्वचिन्तनम्, स्नेहशक्तिशीलशौर्य देशभक्तिभूषितम्। साधयेम शीघ्रमेव कार्यकर्तृमण्डलम्,
कार्यकर्तृमण्डलं कार्यकर्तृमण्डलं पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परम वैभवं सपदि परम वैभवं सपदि परम वैभवं हिंदू बंधु मेलनेन सर्वदोषनाशनम् उच्च नीच जाति राज्य भेदभाव वारणम् सामरस्य रक्षणेन शांतिपूर्ण जीवनम् कालयोग्यमेतदेव मोक्षदायी दर्शनम् मोक्षदायी दर्शनम् मोक्षदायी दर्शनम् मोक्षदायी दर्शनम् पाठयेम संस्कृतम् जगति सर्वमानवान् प्रापयेम भारतम् सपदि परम वैभवम् सपदि परम वैभवम् सपदि परम वैभवम् व्यक्ति योजकत्वमेव नायकत्वलक्षणम् धर्मसेवकत्वमेव शास्त्रतत्वचिन्तनम् स्नेहशक्तिशीलशौर्य देशभक्तिभूषितम् साधयेम शीघ्रमेव कार्यकर्तृमण्डलम् कार्यकर्तृमण्डलं कार्यकर्तृमण्डलं पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परम वैभवम् सपदि परम वैभवम् सपदि परम वैभवम् जीवनस्य कार्यमेव राष्ट्रकर्म साधना संघशक्तिवर्धनाय दिव्यभव्ययोजना सूचना द्वयमस्ति वयं मोबाइल फोन साइलेंट मध्ये स्थापयामः एवं इदानीं राज्यपाल महोदयाः आगच्छन्तः सन्ति वयं सर्वे उत्थाय तेषां अभिवादनं करिष्यामः माननीयाः राज्यपाल महोदयाः इदानीं समागताः सन्ति एते महोदयाः मञ्चस्थाः भविष्यन्ति वयं सर्वे करध्वनिना तेषां अभिवादनं कुर्मः गुजरात राज्यस्य माननीयाः राज्यपालाः श्री ओपी कोहली महोदयाः इदानीं समागताः सन्ति स्वस्थानम् अलङ्करिष्यन्ति मान्याः महोदयाः स्वस्थानं प्रति आगच्छन्ति तदा अकादमी गानं भविष्यति वयं सर्वे उत्थाय अकादम्याः गानश्रवणं करिष्यामः उपविश्य वयं सर्वे अभिवादनं पुनः कुर्मः उपविशामः स्वस्थाने उपविशामः इदानीं संस्कृतसाहित्य अकादमी गान्धीनगरं
एवञ्च संस्कृतभारत्याः सहयोगेन अस्य कार्यक्रमस्य आयोजनं भवति इति वयं जानीमः। आगच्छन्तु वयं सर्वे अकादमी गानस्य श्रवणं कुर्मः। अकादमी गानम् Thank you.
अकादमी गानस्य श्रवणं वयं कृतवन्तः इदानीं मञ्चस्थानां महानुभावानां ग्रंथ समर्पण पूर्वकं वयं स्वागतं करिष्यामः अस्य कार्यक्रमस्य अध्यक्ष रूपेण विराजिताः सन्ति श्री ओम प्रकाश कोहली महोदयः माननीयाः राज्यपालाः गुजरात राज्यं तेषां स्वागतं कर्तुम् अहं निवेदयामि श्री ब्राग्येश जहा महोदयं कृपया भवन्तः ग्रंथ प्रदान पूर्वकं महोदयस्य स्वागतं सम्माननं च कुर्वन्तु इति ग्रंथ प्रदान पूर्वकं माननीयानां राज्यपालानां ओम प्रकाश कोहली महानुभावानां स्वागतं क्रियते अस्य कार्यक्रमस्य मुख्यातिथि रूपेण समागताः सन्ति श्रीमन्तः श्री नानुभाई वानाणी महोदयः माननीय मंत्रिणः क्रीडा युव सांस्कृतिक प्रवृत्ति विभागः गुजरात राज्यं तेषां अपि स्वागतं कर्तुम् अहं श्री भाग्येश जहा महोदयं निवेदयामि कृपया ग्रंथ समर्पणेन तेषां महानुभावानां स्वागतं कुर्वन्तु वयं कर ध्वनिना तेषां स्वागतं कुर्मः एवञ्च अत्र संस्कृत भारत्याः अध्यक्षत्वेन विराजिताः वर्तन्ते श्री डॉक्टर कृष्णप्रसाद निरोला महोदयः वस्तुतः ते संस्कृत भारत्याः अध्यक्षाः सन्ति किन्तु अत्र अतिथि रूपेण समागता इत्युक्ते तिथिं विस्मृत्य सदा सदैव कार्यं कुर्वन्ति संस्कृतस्य प्रचारस्य प्रसारस्य तादृशाः निरोला महोदयः अत्र उपस्थिताः सन्ति तेषाम् अपि ग्रंथ समर्पणेन स्वागतं कर्तुं श्री भाग्यजा महोदयं निवेदयामि कृपया तेषाम् अपि ग्रंथ समर्पणेन स्वागतं कुर्वन्तु कर ध्वनिना वयम् अपि स्वागतं कुर्मः अत्र उपस्थिताः सन्ति चाणक्य इति सीरियल वयं दृष्टवन्तः चाणक्यः अत्र साक्षात् उपस्थिताः सन्ति चरित्र अभिनेतारः इमे मनोज जोशी महोदयः अत्र अस्माकं मध्ये समागताः सन्ति तेषाम् अपि पुस्तक समर्पणेन स्वागतं करिष्यन्ति श्री भाग्येश जहा महोदयः एवं अत्र उपस्थिताः सन्ति श्रीमन्तः श्री वीपी पटेल महोदयः महोदयः सचिववर्यः सन्ति क्रीडा युव सांस्कृतिक प्रवृत्ति विभाग गुजरात राज्यं तेषां स्वागतं कर्तुम् अहं निवेदयामि मनोज ओझा महोदयं एते महामात्राः सन्ति साहित्य अकादम्याः ते कृपया ग्रंथ समर्पणेन महोदयस्य स्वागतं कुर्वन्ति वयमपि कर ध्वनिना श्री वीपी पटेल महोदयस्य स्वागतं कुर्मः इदानीं मञ्चस्थानां महानुभावानां वयं ग्रंथसमर्पणेन स्वागतं कृतवन्तः किन्तु शाब्दिकं स्वागतं कर्तुम् एवञ्च समुपस्थितानां महानुभावानां भूमिकां वक्तुम् अहं माननीयान् परम पूज्यान् श्री भाग्येश जहा महोदयान् निवेदयामि कृपया भवन्तः अत्र भूमिकां एवं शाब्दिकं स्वागतं च कुर्वन्तु इति वागर्थौ इव संप्रुक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ नमः सभायै राज्यपालः महाभागः ओपी कोहली महोदयः ज्ञानिनः देशभक्ताश्च स्वागतं त्वे पुनः पुनः नानुभाई महाभागः संस्कृतिमंत्री पदारूढाः सुरतस्य प्रातिनिध्यं ते कुर्वन्ति सुमेघया अत्र उपस्थितः कृष्णप्रसाद निरोल्ला महाभागः मम सुरदः अस्माकं परम मित्रवर्यः अभिनेतारः मनोज जोशी महाभागः उपस्थितः अस्माकं टीम मेंबर इति हिमांजय पालीवालः महाभागः संगठन मंत्री रूपेण
उपस्थितः अपि च अस्माकं विभागस्य सचिवः नूतन सचिव पदारूढः मम अनुजः वीपी पटेल महोदयः अपि च विद्वज्जनः उपस्थितः सर्वे संस्कृतभावकाः अत्र उपस्थितः गुजराती भाषायाः अतीव वरिष्ठः कविवर्याः माधव रामानुज महाभागः चिनु मोदी महामहोदयः राष्ट्रपति पुरस्कारेण सम्मानिताः संस्कृत पण्डिताः विजय पंड्या महोदयः अपि च संस्कृत कवयः हर्षदेव माधव महाभागः पालनपुरतः आगतः संस्कृत परिवारस्य वरिष्ठः गिरीश ठाकर महोदयः उपस्थितः अस्माकं संस्कारधाम इति संस्थायाः अध्यक्षः आरके शाह महोदयः अत्र उपस्थितः वासुदेव पाठकः महाभागः कमलेश चौक्षी महोदयः अपि च अन्याः महानुभावाः बान्धवाः भगिन्यश्च अहम् अकादमी पक्षतः स्वागतं व्याहरामि स्वागतं स्वागतं यथा वयं जानीमः यत् स्वर्णिम जयन्ती अवसरे तत्कालीन मुख्यमंत्री महोदयैः नरेंद्र मोदी महाभागैः उक्तं सूचितं वा यत् संस्कृतस्य संस्कृतपण्डिताः वेदपण्डिताः सम्मानकार्यक्रमः भव्यतर भवेत् ते इन्सिस्टवन्तः ते महाभागाः इन्सिस्टवन्तः यत् संस्कृतस्य वायुमण्डलाय निर्माणाय कार्यक्रमस्य स्वरूपं मनोरञ्जकः अपि भवेत् तेन कारणेन तद्दिनात् प्रारभ्य वयं सर्वे जानीमः यत् नाट्यं नृत्यं सङ्गीतम् इत्यादि कार्यक्रमस्य सम्पुटः आनीत्य वयं कार्यक्रमस्य आयोजनं कुर्मः अद्य अपि यथा भवान् जानीमः गान्धीनगरे वयं टाउन हॉल मध्ये एव कार्यक्रमस्य आयोजनं करोति कुर्वन्ति स्म किन्तु अधुना अद्य वर्षात् प्रारभ्य यथा श्वः प्रातः काले भगवतः जगन्नाथस्य रथयात्रा विचरणाय प्रतिचलति तदेव अस्माकं सरस्वत्याः रथम् अत्र टागोर हॉल मध्ये आगतः प्रथमवारम् एवं कर्णावत्यां अस्मिन् कार्यक्रमस्य आयोजनं कृतं वयं सर्वे प्रोत्साहकाः भवामः भवतः दर्शनाय अद्य अपि अद्य कार्यक्रमे मेघदूतस्य अपि स्मरणं कुर्मः यथा मया एकस्मिन् वर्षे अपि लिखितं गान्धीनगरं स्मृत्य एकं पद्यं लिखितं यत् त्वं जानीहि वसति नगरं गान्धिनाम्ना प्रसिद्धं त्वं जानीहि वसति नगरं गान्धिनाम्ना प्रसिद्धं यत्र द्रुमः समीरकवयः नृत्यमानाः स्वधन्यः मार्गस्कन्धे किसलयजुटं कथ्यते का कविता प्रायः प्रोक्तं नगरमुपवनं प्रकृतिप्राणदात्री यथा प्रकृति अपि अधुना वर्षाधारया अतीव प्रसन्ना दरीदृश्यते तेन कारणेन अस्माकं मनोरञ्जनस्य अपि वृद्धिः भवेत् अहं पुनः पुनः सर्वेषां समवेता अत्र उपस्थिताः सर्वेषां स्वागतं करोमि पण्डितानां प्रति मम ऋणस्वीकारम् अपि प्रदर्शनीं करोति प्रकटीकरोमि पुनः एकवार जयतु संस्कृतं जयतु भारतम् धन्यवादः इदानीं संस्कृतभारत्याः अध्यक्षः डाक्टर् कृष्णप्रसाद निरोलाजी प्रासङ्गिक उद्बोधनाय निवेद्यन्ते कृपया भवन्तः अत्र आगत्य अस्मान् उद्बोधयन्तु मार्गदर्शनं च कुर्वन्तु वसुदेवसुतं देवं कंसचाणूरमर्दनं
దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. శేయం హి సంస్కృతాభాష దివ్యా భవ్యా చ భారతి, పఠతాం వదతాం నిత్యం చిత్తశాంతిర్భవేద్ధ్రువం. ఓం శాంతి శాంతి. యద్యపి భాగ్యేశ్ మహోదయేన పద్యాత్మకం స్వాగతం కృతం, మయాపి కించిత్ చింతితం పద్యాత్మకం స్వాగతం కృత్వా అగ్రే వదామి. సింహాసనే విరాజంతే రాజ్యపాలమహోదయా, ఓంకారేణ శమాయుక్తా కోలీకులభూషణా. నానుభాయి మహాభాగా సంస్కృతాసక్తమానసా, ఏతే చత్రైవ రాజంతే మంత్రిణో మానదా సదా. ఏకాదమ్య సమాధ్యక్ష హృదయ కవిత్వమానసా, కవయ సంతి ఏతే భాగ్యశాశ్చ విరాజంతే కర్మణి కుశలాయిమే. విపి పటేల సచివ తేపి చాత్ర ప్రసన్నధి, రాజంతే చ మహాభాగా సంస్కృతాసక్త మానసా. అద్య విశేష కళాకార సాక్షాత్ చాణక్య, తస్య వచనం తో వయం జానీమ, చాణక్యస్య సామాన్య నహి హోతా హై. కలయతి కళాం చాత్ర అభినయేన సర్వథా, జోషికుల సముత్పన్నా మనోజ శోభతేతరా. అత్ర సంతి మానారా పండితా సర్వే సర్వశాస్త్ర విశారదా, సర్వేషాం వందనం కృత్వా వాగ్విలాసం కరోమిహం. కించిత్ అగ్రే చింతయామి. మిత్రాణి, సంస్కృతోపాసకానం వేదమూర్తీనాం సన్మాననం కేవలం రాజధర్మ న అస్మాకం సర్వేషాం సమాజస్య ధర్మ అస్తి. కీట భ్రమర న్యాయ అస్తి. కీట భ్రమర న్యాయ నమ ఏక భ్రమర భవతి. కీటమానీయ భిత్తికాం మమృతికాయాం కోశం కృత్వా స్థాపయతి కీటం. అనంతరం ప్రతిదివసం కించిత్ కించిత్ శ్రావయతి. దశ పంచదశ దినాని స కీట భ్రమర భవతి. ఏతే పండితాస్తు పంచవర్ష ఆరభ్య పంచషష్టి వర్ష పర్యంతం సంస్కృతస్య ఉపాసనాం వేదస్య ఉపాసనాం కృతవంత సాక్షాత్ సంస్కృత వేదమూర్తయః శాస్త్రమూర్తయః సంతి. ఏతేషాం కలత్ కరతాడనేన న కరతాడనం నమ పలాయనం తథా ఓంకారేణ స్వాగతం కురుమ. ఎతాశాం అభినందనం అస్మాభిః క్రియతే. మానోహి మాతాం ధనం మానసహిత విషపియే శంభుభయే జగదీశ్, మాన వినా అమృత పియే రావు కటాయే శిష్. మానోహి మహతాం ధనం, మహతాం ధనం అసి మానం. కింతు ఎతత్తు సుభాషితమస్తి. ఇదానీం తు భిన్నం అస్తి జీవనం, అర్థమయ జీవనం. అర్థమయ జీవనం అస్తి. సర్వే గుణా కాంచనమాశ్రయంతే. కాంచనం వినా కేవలం సన్మాననం వందనం కురుమ తత్ పర్యాప్తం నాస్తి. అతః సర్వకార ఏకాదంబి ద్వారా ఆర్థిక రూపేణ అపి సన్మాననం క్రియతే. కించిత్ పత్రం పుష్పం పర్యాప్తం నాస్తి. ఆజీవనం కృతం సర్వం త్యక్త్వా మన వేదస్య ఉపాసనాం కృతవంతః. అనంతరం వృద్ధ అవస్థాయం కించిత్ ప్రాప్తం తేన కిం. ఇదానీం వేదమూర్తయః న ప్రాప్నువంతి. కేచన గుజరాతే తు యజుర్వేదేశ కేచన సంతి, సామవేదేశ అథర్వేదేశ ద్విత్రాః ఏవ, ఋగ్వేదేశ నైవ సంతి. తస్య కారణం కిం? వయమేవ. ఆజీవనం సంస్కృత సేవాం కరోతి, వేదపఠనం కరోతి, తమాజం ఆగచ్చే తస్య సన్మానమేవ నభవతి. ఇతస్తత అటనం కృత కథమపి జీవనం యాపయతి.
वयं किञ्चित् मरणासन्ने यदा गङ्गाजलं स्थापयामः तदं सन्मानं कुर्यात् कृत्वा वयम् अस्माकं वयं धन्या वयं मन्यामहे तथा न भवति यथा विदेशेषु यथा भवति वृद्धावस्था भवति तत् किञ्चित् वृत्तिः मिलति वृद्धावस्थायां तादृशी वृत्तिः भवतु यथा वेदव्याठिनः भवन्ति षष्टिवर्षात् अनन्तरं यदा वृत्तिः भवेत् तादृशी व्यवस्था चेत् पुनः युवकः अपि पठितुम् आगच्छे एतादृशी दशा न भवेत् वेदस्य तु अस्माकं प्रमाणेषु प्रत्यक्षप्रमाणम् अस्ति प्रत्यक्षानुमानं मिथ्या वा यस्तुपायो न विद्यते येन विदन्ति वेदेन तस्मात् वेदस्य वेदता वेदशब्दप्रमाणम् अस्ति विद्यन्ते ज्ञायन्ते चत्वारः पुरुषाः इति चत्वारः पुरुषाः धर्मार्थकाममोक्षः इति वेदः साक्षात् वेदस्य ज्ञानराशिः वर्तते वेदशास्त्रम् अस्ति शास्नोति शंसति इति शास्त्रं शास्ति कथयति शंसनम् इति कथयति साक्षात् भगवतः मुखात् निःश्वसितं वेदः भगवतः मुखे भगवान् वेदस्य मुखेन वदति अस्मान् सूचयति अक्षरमा दिव्यः कृष्मत् कृषस्वः धनेरमश्व बहुमन्यमानः द्यूतक्रीडां मा करोतु कृषिकार्यं करोतु कृषिकार्यतः यत् धनं लभ्यते तेन सन्तुष्टः भवतु इति कृषिकार्यस्य सूचनां ददाति वेदपर्याय पर्यावरणस्यापि चिन्तनं करोति दीर्घायुष्ते ओखते खनिता तस्मै दत्वा खनाम्यहम् अतस्तं दीर्घायुभूता शतवत्सा विरोहिता हे वृक्ष वृक्षस्य रोपणं कुर्मः गर्तं कृत्वा तत्र स्थापनं कृत्वा वयं प्रार्थयामः हे वृक्ष हे वनस्पते भव दीर्घायु भव शतवत्साः शतवत् शाखायुक्ता भव अनन्त अस्मानपि दीर्घायुष्यं करोतु इति पर्यावरणस्य जीवि तत्र वेदस्य चर्चां राष्ट्रस्य चर्चां करोति ततो राष्ट्रं ततो राष्ट्रं बलं भोजस्य जातं तस्मै देवा उपसन्तु इति तत् स्त्रीणामपि सन्मानः साम्राज्ञी भव ससुरे इत्यादि इत्यादि तथापि वेदस्य एतादृशी दशा अस्ति वेदो अखिलो धर्ममूलम् अस्माकं मूलं धर्मं छिन्नमूल्ये नैव शाखा न शब्दम् अतः किञ्चित् अस्माभिः वेदस्य रक्षणविषये शास्त्ररक्षणविषये चिन्तनं करणीयं संस्कृतभारती इदानीं सम्भाषणात् आरभ्य शास्त्रपर्यन्तं चिन्तनं करोति अस्माकं सम्भाषणात् भाष्यपर्यन्तं वेदभाष्यमपि चिन्तनं करोति इदानीं सर्वेपि युवकाः युवत्यः प्रौढाः सर्वेपि निःस्वार्थभावेन कार्यं कुर्वन्तः सन्ति अस्माकं सद्भाग्यं संस्कृतकार्यक्रमे कवयः विद्वांसः नैयायिकः तत्र नेतारः अभिनेतारः सर्वेपि संस्कृते इदानीम् आगच्छन्तः सन्ति भारते विद्वत्परिषद्वारा विद्वांसः अपि अत्र समागताः सन्ति ऐ ए एस् जनाः अपि संस्कृतभारत्याः सह सन्ति इदानीं सुप्रीम् कोर्ट् न्याय उपन्यायाधीशस्य पूर्व अध्यक्षा न्यायाधीशा बालकृष्णस्वामिनः अपि इदानीम् अस्माकं छात्राः सन्ति इदानीम् एते राज्यपालमहोदयाः अपि संस्कृतस्य छात्राः सन्ति संस्कृतं पठन्तः सन्ति भाग्येश महोदयः यदा निवृत्ताः अभवन् तदानीं तस्मिन् एव दिवसे घोषणां कृतवान् अहं संस्कृतभारत्याः कार्यकर्ता अस्मि इदानीं कार्यं कुर्वन्तः सन्ति कारयन्ति च अत्र सन्मानितः पण्डितः युवकः वृद्धाः अपि सन्तु सन्ति इति सन्मानितः न अद्य वृत्ताः सन्ति संस्कृतकार्याय निवृत्ताः न प्रवृत्ताः अद्य आरभ्य संस्कृतकार्यं कुर्वन्तः सन्ति ते प्रतिवचनस्य अहं प्रतीक्षां करोमि अहं वृत्तोऽस्मि इति ते अपि वदेयुः संस्कृतकार्यं करणीयम् आगच्छन्तु आगामि पञ्चवर्षेषु गुजराते ग्रामे सर्वे ग्रामे संस्कृतं संस्कृतजने मुखे संस्कृतं भवतु इति कृतसङ्कल्पः भवेमः अद्य प्रायः चत्वारिंशत् कुटुम्बगृहाणि सन्ति इतोपि प्रायः डिमाण्ड् अस्ति याचनां कृ वयं कुटुम्बिनः सकाशात् पठितुम् इच्छामः अद् अग्रिमे वर्षे 100,000 कुटुम्बजनाः भवेयुः अतः अस्माकं एकादम्याद्वारा चिन्तनं भवेत् केषाम् अपि सन्मानं करणीयमिति चिन्ता भवेत् अग्रिमवर्षे भाग्यशमहोदय 5 वा 10 कुटुम्बानां प्रतिवर्षं सन्मानं करणीयं भविष्यति
अतः यदि सन्माननं यदा क्रियते तर्हि अवश्यमेव जनाः आगच्छन्ति पठन्ति पठन्ति च एकवारं भारतं भारतं भवेत् अदे सर्वेपि मिलन्तु एत दिव्यं एदं दिव्यं भव्यं च भारतं पुनः द्रष्टुं शक्ष्यामः इत्येव उक्त्वा अन्तिमं श्लोकद्वयं रचितं तत् उक्त्वा विरमामि संस्कृतं संस्कृतिश्चैव संस्कृतं संस्कृतिश्चैव सकारा सभ्य संस्कारा सभ्यता तथा सत्सङ्गम सत्सङ्ग पञ्चमश्चैश्च चेत् सकारा पञ्च दुर्लभाः संस्कृतं मुखतो यातं संस्कृतं मुखं मुखतो इदानीं गतं संस्कृतश्च दिवङ्गता संस्कारा लुप्ततां यातः भ्रष्टाचारसमागता अर्थसाधनमग्नेषु विद्वत्सु स्वार्थसाधने विस्मृतानि च शास्त्राणि गीता षड् दर्शनानि च संस्कृतौ विकृति याता भ्रष्टाचारसमागता शास्त्रविदे तिरस्कारात् विसङ्गतसमागताः मित्राणि शास्त्रमूलं हि संस्कारा शास्त्रमूलं हि सभ्यता सर्व कारणं च चात्र संस्कृतेषु प्रतिष्ठितं संस्कृतं पठन्तु सर्वं अन्तिमम् अस्ति सम्भाषणात् समारभ्य धर्मशास्त्राणि यानि च पठित्वा वेदभाष्यं च जिजिविषेत् शतं समा जिजिविजे शतं समा ॐ शान्तिः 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 धन्यवादः मञ्चस्थानां सर्वेषां परिचयः अस्ति किन्तु एकः अवशिष्टः तत्र अन्ते विराजितः अस्ति हिमाञ्जय पानिवाल् महोदयः संस्कृतभारत्याः गुजरातप्रान्तस्य सङ्घटनमन्त्री तेषामपि वयम् अभिवादनं कुर्मः इदानीं बहुषु चलचित्रेषु अभिनयं कृतवन्तः एवं येषां चाणक्य इति नाटकं सुप्रसिद्धं वर्तते ते मान्यः श्रीमन्तः मनोज जोशी महोदयः स्वकीयविचारान् प्रकटीकर्तुं निवेद्यन्ते कृपया अत्र आगत्य स्वकीयविचारान् प्रकटीकुर्वन्तु इति मान्यः मनोज जोशी महोदयः नमस्कार मंच पर उपस्थित महामहिम राज्यपाल महोदयः भाग्येश झा साहेब मारा मित्र छे अने मार्गदर्शक पण छे થોડાક દિવસ પહેલાં ફોન પર વાત થઈ મને કે આવી રીતનો એક કાર્યક્રમ છે અને આષાઢસ્ય પ્રથમ દિવસે જેમ કાલિદાસને આષાઢના પ્રથમ દિવસે મેઘને જોઈને મેઘદૂધ સૂચ્યું અને એ વિશ્વ પ્રસિદ્ધ થયું એ કાલિદાસને હું સાષ્ટાંગ દંડવત કરું છું મહાકવિ કાલિદાસને મને કહે કે તમે આવો અને મેં કીધું આ જો અદ્ભુત કાર્યક્રમમાં જો હું ન જાઉં તો હું નગોણો કહેવાઉં એનું કારણ છે કે સંસ્કૃત મારા દાદા વેદશાસ્ત્ર સંપન્ન હતા મારા પિતાશ્રી વેદશાસ્ત્ર સંપન્ન છે જે પોતે શાસ્ત્રી છે હું પોતે પૂર્વ મધ્યમાં સુધી ભારતીય વિદ્યાભવનમાં સંસ્કૃત ભણવા ગયો હતો અને મારા જીવનમાં પહેલી પ્રાર્થના ઉંમર વર્ષ 5 મારી હતી ત્યારે બે વસ્તુઓ હું શીખ્યો હતો મારા દાદા પાસેથી એક ગણપતિ અથર્વ શીર્ષ અને બીજી આ વૈદિક રાષ્ટ્રગીત
ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायताम् आराष्ट्रे राजन्यः शूर इगव्यो दिव्यादिमहारथो जायताम् दोग्धीधेनुर्बोढा नडवनाशुः सप्तिः पुरनिर्धीर्योषाः जिष्णुरथेष्ठाः सभेयो युवास्य यजमानस्य वीरो जायताम् निकामे निकामेनः पर्जन्यो वर्खतु तल्वत्यो न ओखदय पच्यन्ताम् योगक्षेमो न कल्पताम्। હું જો આ ન શીખ્યો હોત તો હું ચાણક્ય શું કાંઈ જ ન કરી શક્યો હોત। જ્યારે લઘુ સિદ્ધાંત કૌમુદી શું છે એ વખતે ઉંમર પણ નહોતી, ખબર પણ નહોતી પડતી, પણ ઓષ્ઠવ્ય અક્ષરનું ઉચ્ચારણ કેવી રીતે થાય, તાલવ્ય એટલે જીભ તાળવે ચોંટે અને એ શબ્દ અક્ષરનું ઉચ્ચારણ કેવી રીતે થાય, દંતવ્ય અક્ષરનું ઉચ્ચારણ કેવી રીતે થાય, તમે તમારા હોઠોથી શબ્દોને કેવી રીતે કટ કરો છો, આ બધી જ સ્પીચની અને અંદરથી એબડોમનમાંથી કેવી રીતે શબ્દોનું ઉચ્ચારણ થાય છે એ મને બધું જ લઘુ સિદ્ધાંત કૌમુદીમાં શીખવા મળ્યું। આજે લોકો કહે છે કે સંસ્કૃત એ કમ્પ્યુટર માટે એક મેથેમેટિકલ વર્લ્ડ માનવા માંડ્યું છે અને ભવિષ્યમાં કદાચ થશે। ક્યાંક અંદર ખૂણે એક દુઃખ હોય છે કે આ આ ભાષા આપણી છે અને આપણી નથી એવી અવસ્થામાં છે। ક્યાંક એ આપણી છે એને આપણી કરવી પડે, અને જો નહીં કરીએ તો આ દેવભાષા, આ ભૂમિની ભાષા જે બધી ભાષાઓનું મૂળ છે બધા જ જાણીએ છીએ, પણ એ ભાષામાં જે સમૃદ્ધિ છે, જે ભાષાના નામમાં જ એની ડિગ્નિટી છે, સંસ્કૃત જે સુસંસ્કૃત છે, એ જ જો આપણે આપણા સંતાનોને ન શીખવાડીએ। કારણ કે હું જ્યારે ચાણક્ય નાટક કરું છું ત્યારે પળે પળે પદે પદે મને આ વાતનો અનુભૂતિ થતી હોય છે। દરેક મા બાપ પોતાના સંતાનોને ચાણક્ય શું છે જોવા માટે લઈ આવે છે, હિન્દીમાં છે નાટક। નાટક જોયા પછી ઘણા બધા માણસો એમ કહે છે કે તમે થોડીક ભાષા ઓછી કરશો, થોડીક ડાયલ્યુટ કરશો તો બધાને સમજાશે। મેં કીધું હું નહીં કરું, અને લેખક મિહિર ભૂતાએ જ્યારે આ નાટક લખ્યું ગુજરાતીમાં ત્યારે સંસ્કૃત પ્રચુર ગુજરાતી, અને જ્યારે હિન્દીનો અનુવાદ કર્યો ત્યારે પણ સંસ્કૃત પ્રચુર હિન્દી જ હતું। તો ઘણા બધા લોકો આવીને કે હમણાં અમેરિકા લઈને ગયો, 12 પ્રયોગ કર્યા, 12 પ્રયોગમાં અમેરિકાના કોઈ પણ માણસને આ ભાષા અઘરી લાગી નથી। એના સંવાદોમાં ખાલી મને લાગે છે કે માત્ર ક્રિયાપદ કે અમુક શબ્દો જ હિન્દી હશે, બાકી લગભગ બધા જ શબ્દો તત્સમ એટલે જે સંસ્કૃતમાં છે એ બધા જ શબ્દો એમાં સમાવી લેવામાં આવ્યા છે। એટલે આ ભાષા હતી, એટલે મારી જીભ છે ને એઝ એક અભિનેતા તરીકે આમ પેન્સિલને અણી કાઢીએ ને એવી રીતની અણી નીકળી, જરાક પણ હ્રસ્વ દીર્ઘયની ભૂલ થાય તો ફટ દઈને મારા દાદાનો ફટકો પડતો કે આ ભૂલ કરી, કે આ શું છે,
આજે પર્સપેક્ટિવલી મોટા થયા પછી જ્યારે એનું સિંહાવલોકન કરીએ છીએ, જ્યારે પાછળ વળીને જોઈએ છીએ પર્સપેક્ટિવલી, ત્યારે ખબર પડે છે કે હું આ શું કામ મેળવી શક્યો. જો આ મારી પાસે ન હોત તો આટલી શુદ્ધ રીતે હું ભાષા જ ન બોલી શક્યો હોત. અને જે એક અભિનેતા તરીકે શબ્દ ફેંક હોય, એ શબ્દ ફેંક્યા પછી, એ શબ્દનું ઉચ્ચારણ કર્યા પછી એનો જે અસર છે એ હૃદય સોસરવી અને મસ્તિષ્ક સોસરવી જવી જોઈએ. એ વાત આ સંસ્કૃત ભાષામાં છે. એ હું એક અભિનેતા તરીકે આનું વર્ણન કરી રહ્યો છું. આ ભાષાએ મને ઘણું બધું આપ્યું. હું બહુ વાર નહીં લઉં. હું એક ચાણક્ય નાટકનો એક પ્રવેશ આપની સમક્ષ પ્રસ્તુત કરીશ. આજે નિષ્ઠાનો કેટલો બધો અભાવ છે આપણે જોઈએ છે. એ નિષ્ઠા એટલે શું અને નિષ્ઠા કોની પ્રત્યે હોવી જોઈએ. બીજું એક વાત કહું કે જો મુદ્રા રાક્ષસ અને કૌટિલ્ય અર્થશાસ્ત્ર આ ગ્રંથો જો ન વાંચ્યા હોત તો ચાણક્ય નાટક પણ ન થઈ શક્યું હોત. કારણ કે એના મૂળિયા, આ નાટકના મૂળિયા એમાં છે, એની ઉપર જ આધારિત આ નાટક છે. તો નિષ્ઠાનો કેટલો બધો અભાવ છે આપણે બધી જગ્યાએ જોઈએ છે ને, પદે પદે જોઈએ છે. મુદ્રા અમાત્ય રાક્ષસને હવે ચાણક્ય એટલા સુંદર શું રાજ નીતિ એ કેવી કેવી રીતની શુદ્ધ નીતિ હોવી જોઈએ કે એક એક અશુદ્ધ માણસને, માણસ પ્રત્યે જેની નિષ્ઠા હતી, એવા નિષ્ઠાવાન અમાત્ય રાક્ષસને પોતાની તરફ પોતાની પાર્ટીમાં કેવી રીતે લઈ આવ્યા ચાણક્ય, અને એ નિષ્ઠાની વ્યાખ્યા કેવી રીતે એમને સમજાવી, અને કૌટિલ્ય અર્થશાસ્ત્રનું મૂળ કેવી રીતે સમજાવ્યું, એની વિશેની આ એક સોલિલોકી છે, એક સ્વગત છે. નિષ્ઠા નિષ્ઠા ય પદાર્થ અતિ દિવ્ય હૈ, હે અપ્રતિમ અતિ દિવ્ય હૈ, કિંતુ ઉસકે લિયે પાત્ર ભી દિવ્ય હોના આવશ્યક હૈ. ધનનંદ નામક જિસ વિષવૃક્ષ કો આપ અપની નિષ્ઠા કે અમૃત સે સિંચ રહે થે, ઉસ વિષવૃક્ષ કા ગુણધર્મ થા કેવલ વિષફલ ઉત્પન્ન કરના. રત્ન કેવલ વસુંધરા મે હોતે હૈ દેવ, વંશ કુલ ગોત્ર મે નહીં હોતે કદાપી. इसलिए आपकी निष्ठा का पात्र कोई भी एक व्यक्ति नहीं हो सकता, केवल समष्टि हो सकती है, केवल समष्टि. ये पाटलिपुत्र के दुर्ग की दृढ़ता आपका आशय नहीं हो सकता, समग्र भारतवर्ष की अखंडितता ही आपका आशय हो सकता है. निष्ठा निष्ठा ये पदार्थ अति दिव्य है, हे अप्रतिम अति दिव्य है. और निष्ठा के पात्र होते हैं केवल जनसमुदाय, उन जनसमुदायों के सुख, उन सुखों की व्यवस्था और व्यवस्था का धर्म, यही केवल उच्चाशय है, हे महावीर, यही केवल उच्चाशय है. और मेरा स्वार्थ भी वही था. मेरी रुचि नहीं है ये गोधन क्षेत्र संपत्ति में, या अमात्य या महामात्य पद में. मेरी रुचि है इस भारतवर्ष में, भारतवर्ष की इस निस्सहाय दमित शोषित प्रजा के उद्धार में. निष्ठा ये पदार्थ अति दिव्य है, ये अप्रतिम अति दिव्य है. धन्यवाद. मने आ कार्यक्रम में उपस्थित करवा बदल અને મને બોલાવ્યા બદલ, મને આમંત્રિત કર્યા બદલ હું આપ સૌનો આભારી છું. ભાગેશભાઈ, આપનો ખૂબ ખૂબ આભારી છું. ધન્યવાદ. ધન્યવાદ. હા, સાચા અતિથિ કોણ, તો એનું એક ઉદાહરણ અહીં આપણી વચ્ચે છે કે આવીને કહ્યા વગર પણ બેસી જાય
એવા પેટલાદસ્ય વિધાયકા સંતિ માન્યા શ્રીમંત નિરંજન પટેલ મહોદયા તે કૃપયા ઉત્તિષ્ઠંતુ તેષામપિ વયમ અભિવાદનમ કુર્મઃ અસ્મિન કાર્યક્રમે સ્વાગતમ ચ કુર્મઃ. ધન્યવાદઃ. ઇદાનીં સન્માન પ્રાપ્તાનાં પુરસ્કાર લબ્ધાનાં ચ મહાનુભાવાનાં પુરસ્કારાર્પણ વિધિઃ ઇદાનીં ભવતિ. અહં ક્રમેણ નામાની વચમી. તેષાં મહાનુભાવાનાં રાંકવેન સન્માનપત્રેણ પુરસ્કારેણ ચ વયમ અભિવાદનમ કરિષ્યામઃ. આદૌ સર્વપ્રથમં શુક્લ યજુર્વેદ પંડિતાઃ શ્રી પ્રમોદરાય પ્રાણશંકર શુક્લ મહોદયાઃ અત્ર વિરાજન્તે. એતે મહોદયાઃ યજુર્વેદ પંડિતાઃ સંતિ. તેષાં રાંકવેન સન્માનપત્રેણ પુરસ્કારેણ વયમ અભિવાદનમ સન્માનનમ કુર્મઃ. માન્યાઃ રાજ્યપાલ મહોદયાઃ રાંકવેન તેષાં સન્માનનમ કુર્વંતિ એવંચ પુરસ્કારાર્પણમ કુર્વંતિ. વયમ સર્વે કરધ્વનિના પુનઃ ઉત્સાહેન તેષાં અભિવાદનમ કુર્મઃ. ધન્યવાદઃ. તથૈવ સામવેદ પંડિતાઃ શ્રી નારાયણભાઈ રામપ્રસાદ ત્રિપાઠી મહોદયાઃ તેષામપિ વયમ રાંકવેન સન્માનપત્રેણ પુરસ્કારેણ ચ અભિવાદનમ કુર્મઃ. સામવેદ પંડિતાઃ શ્રી નારાયણભાઈ રામપ્રસાદ ત્રિપાઠી મહોદયાઃ એતે સામવેદ પંડિતાઃ સંતિ. સામવેદં જાનંતિ. સામવેદસ્ય અધ્યયનમ અધ્યાપનમ ચ કૃતવંતઃ ઇમે મહાનુભાવાઃ. તેષામપિ સન્માનનમ અસ્મિન પ્રસંગે વયમ કુર્મઃ. વેદશાસ્ત્ર પારંગત સંસ્કૃત પંડિત સન્માનમ તે પ્રાપ્નુવંતિ. ધન્યવાદઃ. તથૈવ શાસ્ત્ર પંડિત રૂપેણ ઇદાનીં સન્માનિતાઃ ભવિષ્યંતિ શ્રી વિશ્વનાથજી શાસ્ત્રી મહોદયાઃ. શાસ્ત્ર પંડિત રૂપેણ તેષાં સન્માનમ અસ્માભિઃ ક્રિયતે. વેદશાસ્ત્ર પારંગત સંસ્કૃત પંડિત સન્માનમ તે ઇદાનીં પ્રાપ્નુવંતિ. વયમ ભૂયો ભૂયઃ શુભકામના યચ્છામઃ. તથૈવ અસ્ય વર્ષસ્ય પંચદશ ષોડશતમસ્ય વર્ષસ્ય વેદશાસ્ત્ર પારંગત સંસ્કૃત પંડિતાનાં સન્માનમ ભવતિ. તત્ર નવીનચંદ્ર અંબાલાલ પંચોલી મહોદયાઃ અથર્વવેદ જ્ઞાતાઃ સંતિ. અથર્વવેદ સંહિતાયાઃ અભ્યાસં કૃતવંતઃ. અથર્વવેદસ્ય કંઠસ્થીકરણમપિ એતે કૃતવંતઃ સંતિ. પેટલાદે પ્રધાનાચાર્ય રૂપેણ સેવાકાર્યં કુર્વંતઃ વર્તન્તે. અનંતરં શાસ્ત્ર પંડિતાઃ વૈયાકરણાઃ ડોક્ટર વસંતકુમાર મનુભાઈ ભટ્ટ મહોદયાઃ સુવિખ્યાતાઃ વૈયાકરણાઃ સંતિ. ઇમે મહાનુભાવાઃ. તેષામપિ સન્માનનમ ક્રિયતે. શાસ્ત્ર પંડિત રૂપેણ તેષાં સન્માનનમ અદ્ય સંસ્કૃત સાહિત્ય અકાદમી પક્ષતઃ ભવતિ. શાસ્ત્ર પંડિતાઃ ડોક્ટર રામકિશોર ત્રિપાઠી મહોદયાઃ એતે અપિ વૈયાકરણાઃ સંતિ. શાસ્ત્ર પંડિત રૂપેણ તેષાં સન્માનનમ ભવતિ. પ્રધાનાચાર્ય રૂપેણ બહુની વર્ષાણિ તૈઃ કાર્યં કૃતમસ્તિ. અધ્યાપનમ કૃતમસ્તિ. વિદ્વાંસઃ સંતિ. વેદશાસ્ત્ર પારંગત સંસ્કૃત પંડિત સન્માનનેન તેષાં વયમ અભિવાદનમ સન્માનનમ ચ કુર્મઃ. અસ્ય વર્ષસ્ય સંસ્કૃત સાહિત્ય ગૌરવ પુરસ્કૃતાઃ ભવિષ્યંતિ ડોક્ટર શાંતિકુમાર પંડ્યા મહોદયાઃ.